वामनं शौरिं गोविन्दं पुरुषोत्तमं वासुदेवं ऋषि माधवं मधुसूदनं दामोदरं पद्मनाभं केशवं गरुडध्वजं गोविन्दम् अच्युतं कृष्णम् अनन्तम् अपराजितम् अदोक्षजं जगद्बीजं सर्गस्थित्यन्तकारिणम् अनादिनिधनं विष्णुं देवदेवं त्रिविक्रमं नारायणं चतुर्बाहं शङ्खचक्रगदाधरं पीताम्बरधरं सौम्यं वनमालाविभूषितम् श्रीवत्सवक्षसं श्रीशं श्रीधरं श्रीपतिं हरिं उपेन्द्रं देवकीसूनुं प्रणमामीरमापतिम् कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविन्दाय नमो नमः नमस्तुभ्यं जगन्नाथ देवकीर्तनयप्रभो वसुदेवात्मजानन्त गोकुलाधार गो गोविन्दगोकुलाधार गोपीकान्तनमोऽस्तु ते ಶ್ರೀಕೃಷ್ಣಾಯ ನಮಃ ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು ಹರೆ ಶ್ರೀನಿವಸ